संस्कृत ईपीजी पाठशालायां पुनः भवतां स्वागतम्। अहमस्मि रमाकान्त पाण्डेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य मुक्तस्वाध्यायपीठे निदेशकत्वेन आचार्यत्वेन च कार्यं कुर्वन्नस्मि। मम अध्ययनस्य विषयः वर्तते साहित्यशास्त्रम्। यथा भवन्तः जानन्ति, भवतां पाठ्यक्रमे नैषधीयचरितस्य प्रथमसर्गः निर्धारितः वर्तते। तत्रापि वयं केषाञ्चन मुख्यांशानाम् अध्ययनं कुर्वन्तः स्मः। तत्र 6 पाठाः भवद्भिः अधीताः। तेषु पञ्चम-षष्ठपाठयोः भवद्भिः हंसस्य वर्णनं पठितं। भवता ज्ञातं यत् हंसः केलिसरोवरे प्रियाभिः साकं रममाणः आसीत्। सः तत्र श्रान्तो भूत्वा शयनम् अकरोत्। तद्दृष्ट्वा राजा नलः तत्सविधे गतवान्, तं च गृहीतवान्। नलेन हंसस्य ग्रहणं दृष्ट्वा अन्ये तस्य ये सहयायिनः हंसाः आसन्, ते सर्वे उच्चैः स्वरं कुर्वन्तः आकाशे उड्डीताः। अनन्तरं नलनिगृहीतः हंसः नैकविधैः वचनैः नलस्य निन्दाम् अकरोत्। अनन्तरं सः पुनः यत्किमपि वदति तत्सर्वं वयम् इदानीं पठिष्यामः। तत्र नलः आत्मदशां वर्णयति। पुनः सः तस्य अभावे तस्य प्रियतमायाः वरटायाः हंसिन्याः का दशा भविष्यति इत्यपि वर्णयति। अथ च तस्य लघुश्रावकानां ये हंसपुत्राः सन्ति तेषां कीदृशी दशा भविष्यति इति सर्वम् अतीव करुणगिरा वर्णयति। तत्सर्वम् अस्मिन् पाठे वयं पठिष्यामः। यत् नलनिगृहीतः सः दिव्यहंसः किं वदति तदिदानीं भवन्तः पठन्तु। हंसस्य नलहस्तप्राप्तिसमाचारं निशम्य हंसपत्न्याः कीदृशी दशा भविष्यति इति हंसः इदानीं वर्णयति। कविः हंसमुखात् वर्णयति। अपि स्वयूथ्यैरसनिक्षतोपमं ममाद्य वृत्तान्तमिमं बतोदिता मुखानि लोलाक्षिदिशामसंशयं दशापि शून्यानि विलोकयिष्यसि। पदच्छेदः। अपि स्वयूथ्यैः असनिक्षतोपमं मम अद्य वृत्तान्तम् इमं बत उदिता मुखानि लोलाक्षि दिशम् असंशयं दश अपि शून्यानि विलोकयिष्यसि। अन्वयः। अपि च अद्य स्वयूथ्यैः असनिक्षतोपमं मम इमं वृत्तान्तम् उदिता सति हे लोलाक्षि 10 अपि दिशां मुखानि शून्यानि विलोकयिष्यसि असंशयं वत। शब्दार्थः। अपि च अद्य अस्मिन् दिने स्वयूथ्यैः स्वसङ्गचरैः हंसैः अर्थात मम सहयायिनः ये हंसाः सन्ति तेषां मुखैः असनिः वज्रः वज्रप्रहारसदृशम् असनिक्षतोपमं वज्रप्रहारसदृशं मम तव प्रियस्य इमं वृत्तान्तम् अनर्थवार्ताम् अर्थात नलहस्तपतनस्वरूपां वार्ताम् इत्यर्थः। उदिता उक्ता सती हे लोलाक्षि हे चंचलनयने 10 संख्याकानि सर्वाण्यपि इत्यर्थः। दिशां मुखानि प्राच्यादीनां दिक् सम्मुखस्थानानि शून्यानि रिक्तानि विलोकयिष्यसि द्रक्ष्यसि। अर्थात यूथ्यैः सह मम अनागमनं विलोक्य यदा भवती तेषां मुखात् नलहस्तपतनविषयकं वृत्तान्तं भवती श्रोष्यति तदा भवत्याः कृते सर्वाः अपि दिशाः शून्याः भविष्यन्ति इत्येव कवेः अत्र अभिप्रायः। भावार्थः। हंसः वदति पुरा स्वाभाविकरूपेण मुग्धत्वात् किन्तु इदानीं शोकेन किं कर्तव्यविमूढत्वात् हे चञ्चलनेत्रे अद्य मम स्वयूथ्यैः हंसैः वज्रप्रहारसदृशम् इदं मरणवृत्तान्तं श्रुत्वा त्वं निश्चितमेव दिशामुखानि शून्यानि अवलोकयिष्यसि। अर्थात भवत्याः कृते न कोऽपि साहाय्यः भविष्यति। हंसपत्नी तपस्विनी वर्तते, अतः तत्कथनस्य अभिप्रायोऽयं यत् सा तं विना जगति सर्वं शून्यमिव अवलोकयिष्यति। विशेषः।
अत्र प्रिया संदर्भे प्रयुक्ते चंचल नेत्रे इति संबोधन पदेन हंसप्रियायाः मुग्धात्वं प्रतीयते। तेन च हंसाभावे तत्प्रियायाः असहायत्वम् अबलाभावश्चापि अभिव्यज्यते। तदनुभूत्यापि हंसस्य अतिशयशोकत्वम् इति ध्वन्यते। अलङ्कारः अस्मिन् पद्ये असनिक्षतोपमं वृत्तान्तम् इत्यत्र वृत्तान्तस्य वज्रसदृशत्वम् इति प्रतिपादितम्। अतः उपमा अलङ्कारः तल्लक्षणं साम्यं वाच्यम् अवैधर्म्यं वाक्यैक्ये उपमा द्वयोः। एवञ्च पूर्वार्धे मकारस्य असकृत् आवृत्तित्वात् अत्र वृत्त्यनुप्रासः अपि वर्तते। इतोपि उत्तरार्धे च दिशा दशा इत्यत्र समान व्यंजन समुदायस्य सकृत् अनेकधा साम्यात् अत्र छेकानुप्रासोऽपि विद्यते। तयोः क्रमशः लक्षणम् अनेकस्यैकधा साम्यम् असकृद्वाप्यनेकधा एकस्य सकृदप्येष वृत्त्यनुप्रास उच्यते। अत्र समासः स्वयूथ्यैः स्वस्य यूथ्याः स्वयूथ्याः तैः स्वयूथ्यैः स्वसंघगतैः इत्यर्थः। असनिक्षतोपमम् असनिना क्षतम् इति असनिक्षतम्। असनिः वज्रः तस्य तेन असनिना वज्रेण क्षतं घातितम् असनिक्षतं। तत् असनिक्षतोपमम् असनिना क्षतम् इति असनिक्षतं तत् उपमा सादृश्यं यस्य सः तत् असनिक्षतोपमम्। बहुव्रीहि समासः लोलाक्षी लोले अक्षिणी यस्याः सा लोलाक्षी तत्सम्बुद्धौ। अत्रापि बहुव्रीहि समासः। असंशयं संशयस्य अभावः इति असंशयम् अत्र अव्ययीभावः समासः। न केवलं पत्न्याः हंसिन्याः अपितु पित्रोः भावे अर्थात हंसः तु नलेन गृहीतः। तेन नलेन तस्य वधः अवश्यमेव करिष्यते इति सः विचारयति। हंसाभावे तस्य पत्नी अपि दिवंगता भविष्यति। अतः तयोः मरणानन्तरं शावकानां कीदृशी अवस्था भविष्यति इत्यपि कविः अत्र वर्णयति हंसमुखात्। तत् अतीव करुणापूर्णं वर्णनं वर्तते। ममैव शोकेन विदीर्णवक्षसा त्वयापि चित्रांगी विपद्यते यदि तदस्मि दैवेन हतोऽपि हा हतः स्फुटं यतस्ते शिशवः पराशवः। पदच्छेदः मम एव शोकेन विदीर्णवक्षसा त्वया अपि चित्रांगी विपद्यते यदि तत् अस्मि दैवेन हतः अपि हा हतः स्फुटं यतः ते शिशवः पराशवः। अन्वयं पश्यन्तु। हे चित्रांगी मम शोकेन तव विदीर्णवक्षसा त्वया अपि विपद्यते यदि तद्दैवेन हतोऽपि स्फुटं हतः अस्मि हा यतः ते शिशवः पराशवः भवेयुः। शब्दार्थं पश्यन्तु। हे चित्रांगी हे विचित्रगात्रे लोहितचरणचञ्चुत्वात् अत्र तां हंसपत्नीं सह विचित्रगात्रां वदति। मम शोकेन अर्थात मम नलनिगृहीतस्य हंसस्य शोकेन स्वपत्युः शोकेन एव अर्थात मद्विपत्ति दुःखेनैव विदीर्णवक्षसा विदलितहृदा त्वयापि मत्प्रियया भवत्यापि विपद्यते यदि म्रियते चेत् तत् तर्हि दैवेन अर्थात भाग्येन हतोपि नाशितोपि स्फुटं निश्चयेन पुनः इत्यर्थः हतोस्मि पुनः मृतोस्मि। हा इति विषादसूचकम् अव्ययम्। कस्मात् पुनः हतोस्मि यतः यस्मात् कारणात् ते तव अर्थात हंसपत्न्याः ये शिशवः सन्ति शावकाः सन्ति बालकाः सन्ति तेपि पराशवः भविष्यन्ति मृताः भविष्यन्ति। पितुः अभावे तु कथंचित् तेषां जीवनं भवितुमर्हति किन्तु मातुरप्यभावे पोषणाभावात् ते अवश्यं मृत्युं गमिष्यन्ति इति हंसस्य अभिप्रायः। भावार्थं पश्यन्तु। भार्याम् उद्दिश्य हंसः वदति हे चित्रांगी ममैव शोकेन विदीर्ण हृदया यदि त्वमपि क्षयं गमिष्यसि अर्थात यदि तवापि मृत्युः भविष्यति तर्हि हा अहं दैवेन हतोपि भाग्येन हतोपि पुनः हतः भविष्यामि यतो हि तव मरणानन्तरं पोषणाभावात् आवयोः नवजात शिशवः अपि मृताः भविष्यन्ति। अभिप्रायोऽयं यत् मां विना तत्तोऽपि तेषां जीवनं सम्भाव्यते कथंचित् मम अभावेपि भवती
पालनं कर्तुं शक्नोति शिशूनां, किन्तु तव मरणेन मातुः अपि अभावे पोषणाभावात् आवयोः ये शिशवः सन्ति, आवयोः ये शावकाः सन्ति, ते अवश्यं मृताः भविष्यन्ति इति चिन्तया शिशुमरणभावनया च द्विगुणितं मे मरणदुःखं प्राप्तम् इत्यर्थः। अत्र विशेषः अत्र चित्रांगी इति संबोधनेन हंसपत्न्याः आकर्षकत्वम् अभिव्यज्यते, मनोहारित्वम् अभिव्यज्यते। शिशवः इति कथनेन तेषां नवजातत्वं ध्वन्यते। अनयोः च प्रियां प्रति अतिस्नेहः, शावकान् प्रति च अतिवात्सल्यं व्यज्यते। अनयोः पदयोः चित्रांगी इति पदेन प्रियां प्रति अतिस्नेहः अथ च शिशवः इति पदेन शावकान् प्रति अतिवात्सल्यं ध्वन्यते। तेन च हंसस्य करुणरसश्चाभिव्यज्यते। अलङ्कारः पद्येऽस्मिन् काव्यलिङ्गालङ्कारः यतो हि हंसी शिशूनां मरणं हंस शोकद्विगुणतायाः कारणत्वेन उल्लिखितं। हेतुर्वाक्ये पदार्थत्वे काव्यलिङ्ग निगद्यते इति काव्यलिङ्ग अलङ्कारस्य लक्षणं वर्तते। अथवा हंसमरणं प्रियायाः मरणस्य, प्रियामरणं च शावकमरणस्य कारणत्वेन परिकल्पितम्, अतः कारणमालालङ्कारोऽपि अत्र वक्तुं शक्यते। तल्लक्षणं परं प्रति यदा पूर्वपूर्वस्य हेतुता तदा कारणमाला स्यात् इति। एवञ्च शिशवः परासवः इत्यत्र वः वः इति पदस्यान्तिमाक्षरस्य साम्यात् अत्र पदान्तगान्त्यानुप्रासः तल्लक्षणं व्यञ्जनं चेत् यथावस्थं सहाद्येन स्वरेण तु आवर्ततेन्त्ययोज्यत्वात् अन्त्यानुप्रास एव तत्। तथा च हतः हतः इत्यत्र छेकानुप्रासः, पूर्वार्धे वकारस्य असकृत् प्रयोगाच्च वृत्त्यनुप्रासः, एतेषाञ्च मितः निरपेक्षया व्यवस्थानात् संसृष्टिः वर्तते। इदानीं पुनः पित्रोः अभावे हंसशावकानां परिणतिरेवात्र प्रकारान्तरेण वर्ण्यते। तत् शृण्वन्तु। तवापिहाः विरहाच्छुधाकुला कुलायकूलेषु विलुण्ठ्यतेषु ते चिरेण लब्धा बहुभिर्मनोरथैर्गता क्षणेना स्फुटिते क्षणा मम। पदच्छेदं पश्यन्तु। तव अपि हा हा विरहात् क्षुधाकुलाः कुलायकूलेषु विलुण्ठ्यतेषु ते चिरेण लब्धा बहुभिः मनोरथैः गताः क्षणेन स्फुटिते क्षणाः मम। इदानीम् अन्वयं पश्यन्तु। हे प्रिये, हे चित्रांगी इति पूर्वतः अध्याहार्यं। हे प्रिये, हे चित्रांगी, बहुभिः मनोरथैः चिरेण लब्धाः अस्फुटिते क्षणाः मम ते तव अपि विरहात् क्षुधाकुलाः तेषु कुलायकूलेषु विलुण्ठ्य क्षणेन गताः हा हा। शब्दार्थं पश्यन्तु। हे प्रिये, बहुभिः असंख्यैः मनोरथैः अभिलाषैः, अर्थात एते ये अस्माकं शिशवः सन्ति, तान् शिशून् प्रति अस्माकं याः कामनाः आसन्, ताभिः कामनाभिः अथवा तैः अभिलाषैः, तैः मनोरथैः चिरेण दीर्घकालेन अतीव तपश्चर्यया लब्धाः प्राप्ताः अथ च अस्फुटिते क्षणाः अद्यापि अनुन्मीलितनयनाः। ते सद्यो जाताः सन्ति, इदानीमपि तेषाम् अक्षिणी निमीलितानि एव सन्ति। अतः मम हंसस्य ते पूर्वोक्ताः ये शिशवः सन्ति, तवापि न केवलं ममैवेति भावः, अर्थात आवयोः ये शिशवः सन्ति, तो तवापि विरहात् मम तु मृत्युः नलस्य हस्ते भविष्यति। मम वृत्तान्तं श्रुत्वा मम शोकात् तव मृत्युः भविष्यति। अतः मम विरहः तु अस्त्येव, तव विरहादपि, तव वियोगादपि, तव विपत्तेः अपि ते क्षुधाकुलाः, अस्माकं शिशवः क्षुत्पीडिताः बुभुक्षिताः सन्तः ते स्वसम्पादितेषु स्वनिर्मितेषु कुलायकूलेषु, कुलायः नीडः, नीडान्तकेषु नीडसमीपभागेषु विलुठ्य परिवृत्य लुठित्वा क्षणेन गताः अल्पकालेनैव मृतप्रायाः भविष्यन्ति इति हा हा इति पदेन हंसस्य एतद्विचिन्त्य महान् खेदः व्यज्यते। भावार्थं पश्यन्तु।
हंसेन बहुभिः मनोरथैः चिरकालेन ते शावकाः लब्धाः आसन्। यदा ते शावकाः नासन् तदा तेषां कामना शावकविषयिणी अतीव उन्नता आसीत्। ते यथा कथञ्चित् अतीव कामनया शावकान् लब्धवन्तः। अतः हंसः शिशून् उद्दिश्य विलपति, हे प्रिये, बहुभिः मनोरथैः अस्माकं याः कामनाः आसन् ताभिः सुदीर्घ प्रतीक्षानन्तरं लब्धाः मम ते, अर्थात मम हंसस्य, ते मने हंसपत्न्यः, मने आवयोः ये नवजाताः शावकाः सन्ति ते कीदृशाः सन्ति? ते इदानीमपि स्फुटिते क्षणाः सन्ति। तेषाम् अक्षिणी अद्यापि निमीलिताः सन्ति। ते तु स्वपितुः मुखमपि न दृष्टवन्तः, न वा स्वमातुरेव मुखं दृष्टवन्तः। तादृशाः मम तवापि, अर्थात आवयोः ये शिशवः सन्ति ते आवयोः अभावे स्वकुटुंब निवासार्थम अतीव स्नेहेन स्वहस्तनिर्मितेषु अस्माकं कुलायकूलेषु अर्थात नीडतटेषु विभुक्षया आकुलीभूय लुठित्वा मृतप्रायाः भविष्यन्ति। अर्थात ते तत्रैव आवयोः अभावे बुभुक्षया दिवं गमिष्यन्ति इति हंसस्य अभिप्रायः वर्तते। बहुभिः मनोरथैः चिरकालेन उत्पन्नत्वात् हंसस्य शावकान् प्रति अगाध स्नेहः वात्सल्यं च व्यज्यते। तदेव वात्सल्यं तद्दुःखं द्विगुणितं करोति इति कवेः अत्र वर्णनस्य अभिप्रायः वर्तते। अत्र विशेषं पश्यन्तु। अत्र आकुलाः कुलायकूलेषु इत्यत्र कुलेति क्षणेन अस्फुटिते क्षणाः इत्यत्र च क्षणेति व्यञ्जनसङ्घस्य सकृत् अनेकधा साम्यात् छेकानुप्रासोऽलङ्कारः वर्तते। हाहा विरहात् इत्यत्र हाहा अविरहात् च इत्यत्र हा इति एकस्य व्यञ्जनवर्णस्य असकृत् आवृत्तित्वात् अत्र वृत्त्यानुप्रासोऽलङ्कारः अपि वर्तते। समासं पश्यन्तु। अस्फुटिते क्षणाः, न स्फुटिते इति अस्फुटिते न समासः। अस्फुटिते ईक्षणे येषां ते अस्फुटिते क्षणाः बहुव्रीहि समासः। कुलायकूलेषु, कुलायस्य नीडस्य कुलानि तटानि तेषु कुलायकूलेषु षष्ठी तत्पुरुषः। एवं एतद् उक्त्वा हंसस्य वचनं श्रुत्वा नलः अतीव करुणापूर्णः जायते। अतः हंसस्य वचनेन नलस्य हृदयं द्रवीभावं प्राप्नोति। सः हंसः पुनः अग्रे वदति। सुताः कमाहूय चिराय चुंकृतैर्विधाय कं प्राणिमुखानि कं प्रति कथासु शिष्यध्वमिति प्रमील्य स श्रुतस्य सेकाद्बुबुधे नृपाश्रुणः। पदच्छेदं पश्यन्तु। सुताः कम् आहूय चिराय चुंकृतैः विधाय कं प्राणी मुखानि कं प्रति कथासु शिष्यध्वम् इति प्रमील्य स श्रुतस्य सेकात् बुबुधे नृपाश्रुणः। अन्वयः। हे सुताः, चुंकृतैः चिराय कम् आहूय कं प्रति मुखानि कं प्राणी विधाय कथासु शिष्यध्वम् इति प्रमील्य सः श्रुतस्य नृपाश्रुणः सेकात् बुबुधे। शब्दार्थं पश्यन्तु। हे सुताः, हे मम शावकाः, हे पुत्राः। चुंकृतैः, चूंकारैः, चूंग इति पक्षि शावकऋतैः इत्यर्थः। चिराय बहुकालपर्यन्तं कं जनविशेषम् आहूय आकार्य कं प्रति पित्रोः कतरं प्रति, यतोहि अहं नलहस्ते मरिष्यामि, अथ च मम शोकात् भवतां मातापि दिवं गमिष्यति। अतः आवयोः अभावे पित्रोः कतरं प्रति मुखानि आननानि कंप्राणि कंपनशीलानि चंचलानि इत्यर्थः विधाय कृत्वा कथासु कथामात्रेषु शिष्यध्वं शेषाः भवत। अर्थात आवयोः अभावे न कोऽपि भवतां साहाय्यं करिष्यति, अतः कथाशेषतां गमिष्यन्ति सर्वेपि अस्माकं ये शिशवः सन्ति। अतएव सः हंसः वदति आवयोः अभावे कुत्रापि पित्रोः अदर्शनात् म्रियध्वं सर्वे, मरणकालः प्राप्स्यति। अतः हंसः एवं उक्त्वा मूर्छां प्राप्य पुनः एतत् श्रुत्वा हंसः
मूर्छितः जातः। अनन्तरं श्रुतस्य अर्थात प्रवहतस्य गलितस्य वा दयार्ध भावनया प्रवहमाणानां नृपाश्रूणाम् अर्थात नलस्य नयनजलस्य सेकात् सेचनात् बुबुधे संज्ञां चेतनां प्राप। शिशूनाम् एतां दशाम् उक्त्वा हंसः मूर्छितः जातः। तस्य अवस्थां च दृष्ट्वा राजा नलस्य मनसि करुणाभावः आगतः। तया करुणया नलस्य चक्षुषोः अश्रुप्रवाहः निःसृतः। तस्य पातेन अथवा तस्य सेकात् सः हंसः पुनः चेतनां प्राप्तवान्। भावार्थः हंसः शोकातिरेकात् हे पुत्राः स्वमातरं मां हंसं च विना हृदयस्पर्शिभिः स्वचूंकृतैः कम् आकार्य आवयोः कं प्रति शिरः धारयितुम् असमर्थत्वात् कंपितानि मुखानि कृत्वा विगतकथासु नाममात्रशेषं भविष्यथ इत्यादीनि खण्डितानि वाक्यानि जल्पन् सः हंसः मूर्छितः अभवत्। तदनन्तरञ्च तच्छोकेन कारुण्यगलितस्य नलस्य नेत्राश्रुजलसेचनात् सः पुनः चेतनां प्राप्तवान्। वस्तुतः शोकावेगेन स्खलितवाण्या उच्चारित खण्डोक्तीनां भावोऽयं यत् मातापित्रोः अभावे तच्छावकाः सूक्ष्मैः स्वचूंकृतैः कम् आकार्य भक्ष्यं याचयिष्यथ कं प्रति शिरोधारयितुम् असमर्थत्वात् कंपितानि मुखानि कृत्वा गोष्ठीः करिष्यथ न कमपि प्रति इत्यर्थः। वस्तुतः ते मातापित्रोः अभावेन पोषणाभावात् कथाशेषाः एव भविष्यन्ति इत्येवं विलपन् अतिशयशङ्कितः सः हंसः मूर्छति। ततः तद्दृष्ट्वा करुणार्ध नलस्य नेत्राश्रुजलधाराभिः सः पुनः चेतनां प्राप्नोति। विशेषः यद्यपि खण्डितोक्तिः नौनपदत्वञ्च दोषाय भवति तथापि शोकावेगात् हंसेन तथोक्ते सत्यपिशा खण्डितोक्तिः अत्र करुणरसपोषिका एव, अतः न दोषाय। यथा एकमपि उक्त्वा आनन्दमग्नो स्यात् न्यूनपदता गुणः इति अत्र हंसस्य करुणो रसः अभिव्यज्यते। अत्र अलङ्कारः पद्येऽस्मिन् वर्णितं पक्षिशावकानां चूंकृतमुखकम्पनादिकं चेति स्वाभाविकं, शोकग्रस्ते सति खण्डितोक्तिः अपि स्वाभाविकी, तच्च कविभङ्ग्यावर्णनत्वाच्च स्वभावोक्तिः अलङ्कारः अत्र वर्तते। एवञ्च चिराय विधाय इत्यत्र वृत्त्यनुप्रासः, कं प्राणिमुखानि इत्यत्र णनकारयोः तुल्यस्थानोच्चार्यत्वात् श्रुत्यनुप्रासः। एवं हंसस्य करुणदशां श्रुत्वा मूर्छां च दृष्ट्वा नलोपि अतीव करुणामग्नः भवति, तस्य अश्रुप्रवाहः भवति। तत्सेकाच्च हंसः पुनः चेतनां प्राप्नोति। तदनन्तरं नलस्य हंसग्रहण हेतुकथनं हंसमोचनञ्च वर्णयति कविः। इत्थममुं विलपन्तममुञ्चत् दीनदयालुतयावनिपालः रूपमदर्शि धृतोषि यदर्थं गच्छ यथेच्छमथेत्य विधाय। अस्य पदच्छेदं पश्यन्तु। इत्थम् अमुं विलपन्तम् अमुञ्चत् दीनदयालुतया अवनिपालः रूपम् अदर्शि धृतः असि यत् अर्थं गच्छ यथेच्छम् इति अभिधाय। अन्वयः अवनिपालः इत्थं विलपन्तम् अमुं दीनदयालुतया यदर्थं धृतोषि रूपम् अदर्शि अथ यथेच्छं गच्छ इति अभिधाय अमुञ्चत्। शब्दार्थः अवनिपालः भूपालः नलः इत्यर्थः। इत्थम् अनेन प्रकारेण एवं पूर्वोक्त प्रकारेण विलपन्तं परिदेवमानम् अमुं हंसं दीनदयालुतया कारुणिकतया आर्तकृपालुतया स्वाभाविकदयावसाद्वा यदर्थं यत् प्रयोजनार्थम् अर्थात यद रूप दर्शनार्थम धृतोषि गृहीतोषि रूपम स्वरूपम आकृतिर्वा आदर्शि मया रूप दर्शनार्थम धृतासि इदानीं भवतः रूपम मया दृष्टम भवतः रूपम अपूर्वत्वात् अतीव प्रेम्णा अवलोकितम अतः परम यथेच्छम यथेष्टम मनोनुकूलं स्थानं गच्छ इति अभिधाय इत्युक्त्वा राजा तम अमुञ्चत् मुक्तवान्। भावार्थः
एवं करुणार्दो नलः स्वजननी जाया शावकानांचोद्दिश्य पूर्वोक्त प्रकारेण विलपन्तं हंसम, हे हंस यद रूप दर्शनार्थम त्वं धृतोषि तद्रूपम मया दृष्टम, अतः स्वेच्छया भ्रम स्वस्थानं गच्छ, स्वसहयात्रिभिः साकं गच्छ, स्वप्रियायाः प्रिया समीपं गच्छ, स्वशिशून् गत्वा पश्य इत्यादिकम् उक्त्वा तम अमुञ्चत्। तात्पर्यमिदं वर्तते यत् प्रथमदर्शने सुवर्णपक्षत्वात् तद्बाह्यसौन्दर्येण आकृष्टो भूत्वा नलः समीपतः तद्रूपम् अवलोकयितुम् ऐच्छत्, किन्तु तद्विलापेन नलेन तद्हृदयगतं सौन्दर्यमपि दृष्टम्, अतः स यद्रूपदर्शनार्थं धृतोषि तद्दृष्टमित्युक्त्वा तं हंसं मुञ्चति। विशेषः अत्र यदर्थं धृतोषि इत्यनेन वाक्येन धिगत्सु तृष्णातरलम् इत्यारोपस्य परिहारः कृतः। पद्येऽस्मिन् दीनदयालुतया इत्यत्र दकारस्य सकृत् आवृत्तित्वात् अत्र वृत्यनुप्रासः। एवञ्च इत्थममुं विलपन्तममुञ्चदित्यत्र मकारद्वयस्य यथेच्छं गच्छ इत्यत्र च क्ष इति व्यञ्जनसमूहस्य सकृत् अनेकधा वृत्तित्वात् अत्र छेकानुप्रासः। अस्य लक्षणं तु अस्माभिः पूर्वम् उक्तमेव। समासं पश्यन्तु, यथेच्छम् इच्छाम् अनतिक्रम्य इति यथेच्छम् अव्ययीभाव समासः। दीनदयालुतया दीनेषु दयालुतया अत्र सप्तमी तत्पुरुष समासः। यदर्थं यस्मै इदम् इति यदर्थम् इति चतुर्थी तत्पुरुष समासः इति वर्तते। भवद्भिः पूर्वमेव श्रुतमासीत् यत् कवयः महाकाव्येषु एकस्य छन्दसः प्रयोगं कुर्वन्ति, किन्तु सर्गान्ते पुनः अन्यस्य कस्यचित् छन्दसः प्रयोगं कुर्वन्ति। एतत् छन्दः परिवर्तनं सर्गस्य समाप्तिं सूचयति। अत्र नियमः कश्चन वर्तते, एकवृत्तमयैः पद्यैरवसानेऽन्यवृत्तकैः इति कश्चन नियमः वर्तते। अतः महाकाव्ये प्रतिसर्गान्ते छन्दः परिवर्तनं विहितमस्ति। महाकाव्ये प्रतिसर्गान्ते छन्दः एकवृत्तमयैः पद्यैरवसानेऽन्यवृत्तकैः इति नियमानुसारेण महाकाव्ये प्रतिसर्गम् अन्ते छन्दः परिवर्तनं क्रियते इति कश्चन अस्माकं नियमः वर्तते काव्यशास्त्रिणां। तदनुसारम् अत्र प्रथमसर्गस्य अन्ते दोधकछन्दसः प्रयोगः कृतः। पूर्वं तु महाकाव्येऽस्मिन् वंशस्थवृत्तस्य प्रयोगः कृतः आसीत्। इदानीम् अस्मिन् पद्ये दोधकवृत्तस्य प्रयोगः कृतः। दोधकवृत्तस्य लक्षणं वर्तते दोधकवृत्तमिदं भभभा इति। यस्मिन् पद्ये प्रतिचरणं क्रमशः भगणचतुष्टयं गुरुद्वयञ्च भवतः तत्र दोधकच्छन्दः भवति। अनन्तरम् अन्तिमे पद्ये श्रीहर्षः स्वयं स्वमुखेन स्वपरिचयं वदति। तत् अतीव प्रसिद्धं वर्तते। श्रीहर्षकविराजराजिमुकुटालङ्कारहीरः सुतं श्रीहीरः शुशुवे जितेन्द्रियचयं मामल्यदेवी चयं तच्चिन्तामणिमन्त्रचिन्तनफले शृङ्गारभङ्ग्या महा काव्ये चारुणि नैषधीयचरिते सर्गोऽयमादिर्गतः इति। अस्मिन् पद्ये श्रीहर्षेण स्वीयः परिचयः दत्तः वर्तते। अत्र पदच्छेदः श्रीहर्षं कविराजराजिमुकुटालङ्कारहीरः सुतं श्रीहीरः शुशुवे जितेन्द्रियचयं मामल्यदेवी च यं तच्चिन्तामणिमन्त्रचिन्तनफले शृङ्गारभङ्ग्या महाकाव्ये चारुणि नैषधीयचरिते सर्गः अयम् आदिः गतः। अन्वयं पश्यन्तु। कविराजराजिमुकुटालङ्कारहीरः श्रीहीरः मामल्लदेवी च जितेन्द्रियचयं यं श्रीहर्षं सुतं शुशुवे तच्चिन्तामणिमन्त्रचिन्तनफले शृङ्गारभङ्ग्या चारुणि नैषधीयचरिते महाकाव्ये अयम् आदिः सर्गः गतः। शब्दार्थः श्रीहीरः मामल्लदेवी च यं सुतं शुशुवे तच्चिन्तामणिमन्त्रचिन्तनफले नैषधीयचरिते महाकाव्ये अयम् आदिः सर्गः गतः इति प्रधानं वाक्यं। कीदृशः श्रीहीरः? कविराजराजिमुकुटालङ्कारहीरः इति। किं नामानं सुतं शुशुवे? श्रीहर्षम् इति नामानं सुतं शुशुवे। कीदृशं हर्षं? जितेन्द्रियचयं। कीदृशे? नैषधीयचरितमहाकाव्ये शृङ्गारभङ्ग्या चारुणि इति। एवं पदार्थः।
कविराज मुकुटालंकार हीरा विद्वत्श्रेष्ठ शिरोमणि मुकुटानाम अलंकार रूपो वज्रमणि हीराख्यम रत्नम। श्रीहीरा श्रीहीर नामा विद्वान मामल्ल देवी च मामल्ल देवी नाम्नी स्वमाता च जितेन्द्रिय चयम संयमितेन्द्रिय समूहम यम श्रीहर्षम श्रीहर्षनामानं सुतं स्वपुत्रं शुशुवे जनयामास। तच्चिंतामणि मंत्र चिंतन फले तस्य श्रीहर्षस्य चिंतामणि मंत्र साधना फलभूते श्रृंगार भंग्या श्रृंगार रसेन चारुणी मनोहरे श्रृंगार रस पेशलेत्यर्थः। नैषधीय चरिते महाकाव्ये नल चरितम अवलंब्य विरचिते नैषधीय चरितेत्याख्ये महाकाव्य विधया रचिते प्रबंध काव्ये अयम प्रस्तुतः आदि सर्गः प्रथमः सर्गः गतः समाप्त इत्यर्थः। भावार्थः अयं भावः श्रीहर्षस्य पिता श्रीहीरः विद्वत् समाजे अलंकार भूतत्वात् लब्ध प्रतिष्ठा विद्वान आसीत्। माता च मामल्ल देवी आसीत्। तत्संतति रूपेण जितेन्द्रियस्य श्रीहर्षस्य जन्म अभवत्। तस्यैव श्रीहर्षस्य चिंतामणि मंत्र साधनायाः त्रिपुर सुंदरी देव्याः प्रसादत्वेन तन्मेधया नैषधीय चरितम् इति महाकाव्यं फलितम्। तस्यैव महाकाव्यस्य प्रस्तुतोऽयं प्रथमः सर्गः समाप्तिं गतः। अत्र अलङ्कारः पद्येऽस्मिन् कविराज राजमुकुटालंकार हीरः श्रीहीरः इत्यत्र श्रीहर्षस्य पितरि श्रीहीरे मुकुटालंकार हीरत्वस्यारोपात् अत्र रूपकालंकारः। एवञ्च राजराज हीरः हीरः चयं चिंतामणि मंत्र चिंताफले इत्यत्र अन्ता इति समान व्यंजन समुदायस्य सकृत् अनेकधा साम्यात् अत्र छेकानुप्रासः। एवञ्च श्रृंगार भंग्या इत्यत्र श्रृंगारानुगुणं ङ्गा इति मधुरवर्ण विन्यासात् अत्र वृत्त्यनुप्रासः अलंकारः वर्तते। एवं अत्रापि छन्दः परिवर्तनं वर्तते। अत्र प्रथम सर्गस्य अंतिमे अस्मिन् श्लोके शार्दूल विक्रीडितं छन्दः प्रयुक्तं वर्तते। शार्दूल विक्रीडित छन्दसः लक्षणं सूर्याश्वैर्मसजस्तताः सगुरवः शार्दूल विक्रीडितम् इति तत् लक्षणं वर्तते। अर्थात यस्मिन् श्लोके प्रतिपादं क्रमशः मगणः सगणः जगणः सगणः तगणद्वयं गुरुश्च भवेयुः तत्र शार्दूल विक्रीडित छन्दः भवति। अस्मिन् पद्ये श्रीहर्षं कविराज राजमुकुटालंकार हीरः सुतम् इत्यादि पद्ये शार्दूल विक्रीडितं वृत्तं वर्तते। अस्मिन् पाठे अस्माभिः हंसस्य विलापः पठितः। हंसः विलपति यत् मम सहयात्रिभिः मुखात् यदा मम पत्नी वरटा तपस्विनी हंसी मम वृत्तान्तं श्रोष्यति यत् अहं नलेन गृहीतोऽस्मि तदा तस्याः कीदृशी दुरवस्था भविष्यति। सा अवश्यमेव मम मरणवृत्तान्तं श्रुत्वा मरिष्यति। तस्याः कृते सर्वाः अपि दिशाः शून्याः भविष्यन्ति। कस्यामपि दिशि कोऽपि तस्याः साहाय्यः न भविष्यति इति एवं करुणकरुणं विलपति पत्नीं प्रति अथवा प्रियां प्रति। अनन्तरं स्वशिशूनामपि स्मरणं सः करोति। तस्य शिशवः अतीव आकांक्षया कामनानां बलेन तेन अधिगताः। इदानीं ते सद्यो जाताः सन्ति। तेषाम् अक्षीणि निमीलितानि सन्ति। ते वस्तुतः माता पित्रोः मुखमपि अद्यावधि न दृष्टवन्तः। अतः अहं यदि नलेन गृहीतोऽस्मि अथवा नलः मम वधं करोति तर्हि मम मरणं ध्रुवमेव वर्तते। अनन्तरं च मम मरणवृत्तान्तात् मम पत्नी अथवा मम प्रियतमा हंसपत्नी अपि दिवंगता भविष्यति। आवयोः अभावे निस्सन्देहम् आवयोः शिशूनामपि मरणं भविष्यति। अतः एतत् सर्वं वदन् हंसः करुणापूर्ण हृदयः हंसः मूर्छितो भवति। तस्य तां दशां दृष्ट्वा नलोपि करुणाभावं प्राप्नोति अथ च तं पुनः मुञ्चति। नलः तं स्वस्थानं गन्तुं निर्दिशति। भवान् इदानीं यथेच्छं यत्र वाञ्छति गच्छतु। सः अतीव अहं नलः न वधार्थं भवतः निग्रहणं कृतवान् अपितु भवतः दिव्यस्वरूपं दृष्ट्वैव तस्य दर्शनार्थमेव
अहं भवतः निग्रहणं कृतवान् अस्मि इति वदति, अथ च तं मोचयति। अन्ते श्रीहर्षः स्वपरिचयं ददाति शार्दूलविक्रीडितवृत्ते यत् श्रीहीरः यः महान् पंडितः आसीत् सः तस्य पिता आसीत्, मामल्लदेवी च तस्य माता आसीत्, अथ च चिन्तामणिमन्त्रस्य प्रभावात् तेन अयं चिन्तामणिमन्त्रस्य प्रभावात् श्रीहर्षेण इयं काव्यप्रतिभा अर्थात् नैषधीयचरितस्य रचनायाः प्रतिभा लब्धा इति सः स्वयमेव सर्गान्ते वक्ति। एवं श्रीहर्षेण प्रदत्तेन स्वपरिचयेन सह अयं प्रथमसर्गः समाप्तिं गच्छति। यद्यपि अत्र प्रायशः सार्धैकशतं पद्यानि सन्ति, किन्तु अत्र कश्चन अस्माभिः नियमः कृतः आसीत् यत् केचन मुख्यांशाः एव अत्र पाठनीयाः। एवं कृत्वा अस्माभिः केचन मुख्यांशाः विशिष्य केचन मुख्यांशाः अत्र चिताः सन्, ते अत्र अस्माभिः पाठिताः। भवन्तः सर्वेपि तच्छ्रुतवन्तः, अतः भवतां कृते नैषधीयचरितस्य माहात्म्यं किं वर्तते इति अवश्यमेव ज्ञातं स्यात्। पुनर्मिलामः। धन्यवादाः।